हनुमन्मन्त्रः ॐ अस्य श्री हनुमन्मन्त्रस्य श्रीरामचन्द्रो भगवान् ऋषिः अनुष्टछन्दः श्रीहनुमान् देवता ह्रीम् बीजम् श्रीम् शक्तिः किल किल भू इति कीलकम् सर्वारिष्ठनिवारणात्ते जपे विनियोगः ध्यानम् वन्दे विद्यज्ज्वलनमिलसद् ब्रह्मसूत्रोज्वलन्तम् कर्णद्वन्द्वे कनकरचिते पुनरे धारयन्तम् सत्कौपीनम् कपिवरभृतम् कामरूपम् कपीन्द्रम् पुत्रम् वायोरिनसुतसखम् वज्रदेहम् वरेण्यम् मूलमन्त्रः ॐ मै ह्रीम् श्री हनुमते रामदूताय लंका विध्वंसनाय गर्भसंभूताय गर्भ समूतायिगिनी विध्वंसनाय किल किल भू भू कारिणे विभीषणा ह्रीं ह्रूं पट् स्वाहा ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय लङ्का विध्वंसनाय अञ्जनागर्भसम्भूताय साहिनी डागिनी विध्वंसनाय किल किल भूभूकारिणे विभीषणाय हनुमद्देवाय ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं क्रूं पट् स्वाहा ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय लङ्का विध्वंसनाय अञ्जनागर्भसम्भूताय सागिनीडागिनी विध्वंसनाय किल किल भूभूकारिणे भूकारिणे विभीषणाय हनुमद्देवाय ॐ ऐं ह्रीं श्रीं ह्रां ह्री स्वाहा <experiences>